नमश्चण्डिकायै ऋषिरुवाच आज्ञं तास्ते ततो दैत्याश्चण्डमुण्डपरोगमाः चतुरङ्गबलोपेता ययुरभ्युद्यतायुधाः ददृशुस्ते ततो देवीमेषां व्यवस्थिताम् सिंहस्योपरि शैलेन्द्र शृङ्गे महति काञ्चने ते दृष्ट्वा तां समादातुमुद्यमं चक्रुरुद्यताः आकृष्टचापासिधरास्तथान्ये ततः कोपं चकारोच्चैरम्बिका तानरीन् प्रति कोपेन चास्य वदनं मषीवर्णमभूत्तदा भ्रुकुटिकुटिलात्तस्य ललाटफलकाद्रुतं काली करालवदना विनिष्क्रान्ता विचित्रखट्वाङ्गधरा नरमाला विभूषणा द्वीपि शुष्कमांसाति भैरवा अतिविस्तारवदना जिह्वालनभीषणा निमग्ना रक्तनेनादापूर्तरिङ्मुखा सा वेगेनाभिपतिता खातयन्ती महासुरान् सैन्ये तत्र सुरारीणामभक्षयत तद्बलं पार्ष्णिग्राहाङ्कुशग्राहयोधघण्टासमन्वितान् समादायैकहस्तेन मुखे चिक्षेपवारणान् तथैव योधं तुरगैरथं सारथिना सह निक्षिप्य वक्त्रे दशनैश्चर्वयन्त्यतिभैरवम् एकं जग्राहकेशेषुग्रीवायामथ चापरं पादेनाक्रम्य चैवान्यमुरसान्यमपोथयत् तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथा सुरैः मुखेन जग्राहरुषा दशनैर्मथितान्यपि बलिनां तद्बलं सर्वमसुराणां दुरात्मना ममर्दा भक्षयच्चान्यानन्याश्चा ताडयत्तदा असिना निहताः केचित् केचित् खट्वाङ्गताडिता जग्मुर्विनाशमसुरा दन्ताग्राभ्यतास्तथा क्षणेन तद्बलं सर्वमसुराणां निपातितम् दृष्ट्वा चण्डोभिरुद्रावतां काली मतिभीषणां शरवर्षैर्महाभीमैर्भीमाक्षीं तां महासुरः छादयामास चक्रैश्च मुण्डः क्षिप्तैः सहस्रशः तानि चक्राण्यनेकानि विशमानानि तन्मुखम् बभुर्यथार्कबिम्बानि सुबहूनि ततो जहासा तिरुषा भीमम् भैरवनादिनी काली करालवदना दुर्दर्शदशनोज्ज्वला उत्थाय च महासिंहं देवी चण्डमथावत् गृहीत्वा चास्य केशेषु शिरस्ते नासिनाच्छिनत् अथमुण्डोऽभ्यथावत् दृष्ट्वा चण्डं निपातितं तमप्यपातयद्भूमौ सा खड्गाभि रुषा हतशेषं ततः सैन्यं दृष्ट्वा चण्डं निपातितम् मुण्डञ्च सुमहावीर्यं दिशो भेजे भयातुरम् शिरश्चण्डस्य काले च गृहीत्वा मुण्डमेव च प्राहप्रचण्डाट्टः समिश्रमभ्येत्य चण्डिका मया तवात्रौपहृतौ चण्डमुण्डौ महापशु युद्धयज्ञे स्वयं शुम्भं निशुम्भं च हनिष्यसि ऋषिर्वाच तावा ततो दृष्ट्वा चण्डमुण्डौ महासुरौ उवाचकालीं कल्याणी ललितं चण्डिकावचः यस्माच्चण्डञ्च मुण्डञ्च गृहीत्वा त्वमुपागता चामुण्डेति ततो लोके ख्याता देवी भविष्यसि स्वस्ति श्रीमार्कण्डेयपुराणे सूर्यसावर्णिके मन्वन्तरे श्रीदेवीमाहात्मे सप्तमः श्रीजगदम्बार्पणमस्तु